ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ उत्त्वा आमन्दन्तु स्तोमा आः कृणुष्वराधो ओ अद्रिवः अवब्रह्मद्विषो ओजहि। पदापणीन्द्रराधसो निबाधस्व महान् असि न हि त्वा कश्चन प्रति त्वमीशिषे सुतानामिन्द्रत्वमसुतानां त्वं राजा जनानां ये हि प्रेहि क्षयो दिव्या आगोषञ्चर्षणीनां ओभे पृणासि रोदसी। त्यञ्चित्पर्वतं गिरिं शतवन्तं सहस्रिणं विस्तोतृभ्यो ओरुरोजिथा वयमुत्वा दिवा आसुते वयन्नक्तं हवामहे अस्माकं काममापृणा। क्वा अस्य वृषभो युवा आतु विग्रीवो अनानतः ब्रह्माकस्तं सपर्यते कस्य स्वित्सवनं वृषा आजुजुष्वान् अवगच्छते इन्द्रं कवुस्विदाचके। कन्ते एदाना असृक्षत वृत्रहङ्कं सुवीर्या उक्थे कवुस्विदन्तमः। अयन्ते मानुषे जने सोमः पूरुषु सूयते तस्य हि प्रद्रवा पिब। अयन्ते एषर्यणावति सुषोमा आयामधिप्रियः आर्जीकीये एमदिन्तमः। तमद्य राधसे महे चारुं मदा आयघृष्वये ये हि एमिन्द्रद्रवा पिब। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।